निरर्थ्यमानो दशमुख निधनम कोसले स्पृश्य श्रृंगे पुत्रीयामिष्टिमिष्ट्वा ददुषि दशरथ क्ष्माभृते पायसाग्र्यम्। तद्भुक्त्या तत्पुरंध्रीष्वपि शिश्रुषु समम् जात गर्भासु जातो रामस्त्वम् लक्ष्मणेन स्वयमथ भरतेनापि शत्रुघ्ननाम्ना। कोदंडी कौशिकस्य क्रतुवरमवितुम् लक्ष्मणेनानुयातो यातो भूस्तातवाच मुनिकथितमनुद्वन्द्व शान्ताध्वखेदः। नृणाम् त्राणाय बाणैः मुनिवचनबलात् ताटकाम् पाटयित्वा लब्ध्वास्मात् अस्त्रजालम् मुनिवनमगमो देव सिद्धाश्रमाख्यो। मारीचम् द्रावयित्वा मकशिरसि शरैः अन्यरक्षांसि निघ्नन् कल्याम् कुर्वन् अहल्याम् पथि पथ रजसा प्राप्य वैदेहगेहम् बिन्दानश्चान्द्रचूडम् धनुः अवनिसुताम् इन्दिरामेव लब्ध्वा राज्यम् प्रातिष्ठता स्वम् त्रिभिरपि च समम् भ्रातृवीरैस्तदारैः। अरुन्धानेरुषान्धे किल भृगुतिलके संक्रमय्यस्वतेजो याते ये यातोऽस्य योध्याम् सुखमिह निवसन् कान्तया कान्तमूर्ते शत्रुघ्नेनैकदाथो गतवति भरते मातुलस्याधिवासौ तातारब्धोऽभिषेकस्तव किल विहतः केकयादीश पुत्र्याय। ततोक्त्या यातु कामो बलम् अनुजवधू संयुतश्चापधारः पौरान् आरुध्य मार्गे गुहनिलय गतस्त्वम् जटाचीरधारी न वासन्तीर्य गङ्गाम् अधिपदवि पुनः तम् भरद्वाजम् आरानत्वाय तद्वाक्यहेतोः अतिसुखम् अवसश्चित्रकूटे गिरीन्द्रे श्रुत्वा पुत्रार्तिखिन्नम् खलु भरतमुखात् स्वर्गयातम् स्वदातम् तप्तो दत्त्वाम्बुतस्मै निदधित भरते पादुकाम् मेदिनीम् च अत्रिम् नत्वाथ गत्वा वनमतिविपुलम् दण्डकम् चण्डकायम् हत्वा दैत्यम् विराधौ सुगतिम् अकलयश्चारुभो शारभङ्गी नत्वागस्त्यम् समस्ताशरनिकर तपत्राकृतिम् तापसेभ्यः
प्रत्यश्रौषी प्रियैषी तदनु च मुनिना वैष्णवे दिव्यचापे ब्रह्मास्त्रे चापि दत्ते पथि पितृसुहृदं वीक्ष्य भूयो जटायुं मोदाद्गोदा तटान्ते परिरमसि पुरा पञ्चवट्यां वधूत्याय प्राप्ताया शूर्पणख्याः मदनचलधृतेः अर्तनैर्निस्सहात्मा तां सौमित्रौ विसृज्य प्रबलतमरुषा तेन निर्लूननासाम् दृष्ट्वैनां रुष्टचित्तं सरम् अभिपतितं दूषणं च त्रिमूर्धं व्याहिंसीः आशरानव्ययुत समधिकान् दक्षणात् अक्षतोष्मा सोदरीया प्रोक्तवार्ता विवश दशमुखादिष्टमारीच माया सारङ्गम् सारसाक्ष्यास्पृहितम् अनुगतः प्रावधीर्बाणघातम् तन्मायाक्रन्द निर्यापित भवदनुजाम् रावणस्ताम् अहार्षीत्तेनार्तोऽपि त्वम् अन्तः किमपि मुदमधाः तद्वधोपायलाभात् भूयस्तन्वीं विचिन्वन् अकृतदशमुखस्त्वद्वधूम् मद्वधेनेति बुक्वायाते जटायौ दिवम् अथ सुहृदः प्रातनो प्रेतकार्यम् गृह्णानन्तं कबन्धं जघनित शबरीं प्रेक्ष्य पम्पातटे त्वम् सम्प्राप्तो वातकूनुं भृशमुदितमनाः पाहि वातालये पाहि वातालये पाहि वातालये नीतः सुग्रीवमैत्रीं तदनु हनुमता दुन्दुबेः कायमुच्चैः क्षिप्त्वाङ्गुष्ठेन भूयोलुलवितयुगपत् पत्रिणा सप्तसालानि हत्वा सुग्रीवघातोद्यतम् अतुलबलं बालिनं व्याजवृत्या वर्षावेळामनैषीः विरहतरलितस्त्वं मतङ्गाश्रमान्ते सुग्रीवेणानुजोक्त्या सभयमभियतां यूहिताम् वाहिनीं ताम् वृक्षाणां वीक्ष्य धिक्षुद्रुतमथ दयितामार्गणाया वनं राम् सन्देशं चाङ्गुलीयं पवनसुतकरे
प्रादिशो मोदशाली मार्गे मार्गे ममार्गे कपिभिरपि तदा त्वत्प्रिया सप्रयासैः त्वद्वार्ता कर्णनोऽद्य गर्दुरुजव सम्पाति सम्पाति वाक्ये प्रोत्तीर्णार्नोधिः अन्तर्नगरी जनकजां वीक्ष्य दत्त्वाङ्गुलीयम् प्रच्छुद्योद्यानमच्चक्षपणचणरणः सोढबन्धो दशास्यम् दृष्ट्वा पृष्ट्वा च लङ्काम् झटिति स हनुमान् मौलिरत्नम् ददौ ते त्वम् सुग्रीवाङ्गदादि प्रबलकपिचमूचक्रविक्रान्त भूमिचक्रोऽभिक्रम्य पारे जलधि निशिचरेन्द्रानुजाश्रीयमाणः तत्रोक्ताम् शत्रुवार्ताम् रहसि निशमयन् प्रार्थना प्रार्थ्य रोष प्रास्ताग्नेयास्त्र तेजस्रसदुदधिगिरा लब्धवान् मध्यमार्गम् ईशैराशान्तरोपाहृत गिरिनिकरैः सेतुमादाप्ययातः यातून्यामर्द्य दंष्ट्रानखशिखरिशिला कालशस्त्रैः स्वसैन्यैः व्याकुर्वन् तानुजस्त्वम् समरभुवि परम् विक्रमौ चक्रजेत्रा वेगान्नागास्त्रबद्धः पतगपति गरुन्मारुतैः मोचितो भूः सौमित्री स्वत्र शक्तिप्रकृतिगळदसुः वातजानीतशैल घ्राणात् प्राणानुपेतो व्यकृणुत सुश्रुतिश्लाधिनम् मेघनादौ मायाक्षोभेषु वैभीषणवचनहृतस्तम्भनः कुम्भकर्णम् सम्प्राप्तम् कम्पितोर्वीतलौ अखिलचमूभक्षिणम् यक्षिणोस्त्वम् यक्षिणोस्त्वम् गृह्णन् जम्भारि सम्प्रेषितरथकवचौ रावणेनाभियुध्यन् ब्रह्मास्त्रेणास्य भिन्दन् गळततिमबलाम् अग्निशुद्धायाम् प्रगृह्णन् देवश्रेणीवरोज्जीवित समरमृतैः अक्षतैर्ऋक्षसङ्गैः
लंका भर्त्रा च साकं निज नगर मगास्त प्रिय पुष्पकेण प्रीतो दिव्याभिषेकैः अयुत समधिकानि वत्सरानि परियरंसीः मैथिल्यां पापवाच शिव शिव किल तां गर्भिणीम् अभ्यहासीः शत्रुघ्नेनार्दयित्वा लवण निशिचरौ प्रार्दय शूद्रपाशौ तावद्वाल्मीकिगेः कृतवसति रूपासूत सीतासुतौ ते वाल्मीके स्वत्सुतोद्गापित मधुरकृतेः आज्ञया यज्ञवाटे सीतां त्वय्याप्तु कामे चित्चितिम् अविशतशतसौ त्वं च कालार्थितो भूः हेतो सौमित्रिघाति स्वयमथ तरयूमग्न निःशेषभृत्यैः साकं नाकं प्रयातो निजपदमगमो देव वैकुण्ठमाद्यम् सोऽयं मर्त्यावतारस्तव खलु नियतम् मर्त्यशिक्षार्थमेवं विश्लेषार्थिर्निरागस्य जनमपि भवेत् कामधर्मातिशक्त्या नो चेत्त्वात्मानुभूतेः क्व नु तव मनसो विक्रिया चक्रपाणे सत्त्वं सत्त्वैकमूर्ते पवनपुरपते पवनपुरपते व्याधुनु व्याधितापानि